लक्ष्मी गणपति, लंकायां शांकरी देवी, कामाक्षी कांचिकापुरे, प्रद्युम्ने शृंखला देवी, चामुंडे कौशपट्टणे, अलंपुरे जोगुलांबा, श्रीशैले भ्रमरांबिका, कोल्हापुरे महालक्ष्मी, मुहुरे कविरा, उज्जैन्या महाकाली, कीटिकायां पुरुहूतिका, ओडियायां गिरिजा देवी, माणिक्यां लक्षवाटिके, हरिक्षेत्रे कामरूपी, प्रयागे माधवेश्वरी, कालायां वैष्णवी देवी, गया मांगल्य गौरिका, वारणास्यां विशालाक्षी, काश्मीरेषु सरस्वती, सुब्रह्मण्य स्वामी।